शिवशक्तिसमारम्भां भास्कराचार्यमध्यमाम् अस्मच्छ्रीनाथपर्यन्तां वन्दे गुरुपरम्पराम् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्यै स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते रोगानशेषानपहंसि तुष्टारुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताह्याश्रयतां प्रयान्ति सर्वा बाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् ॐ Okay, so we'll do a review of 9, I think from stanza 9 till like about 22. So maybe 11 stanzas each, 30, 15. Wait, hold on. So 40, 32, 60. Okay, so maybe till like 25, 26. So Krishnaveni, you can maybe do till like 26, and Shreya, you can do it from there. ततो युत्तमती वासी देव्या शुम्भनिशुम्भयोः सरवर्षमतीवोग्रं मेघयोरिव वर्षतोः चिच्छेदास्ताञ्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरशुरेश्वरौ निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्यासु चिच्छेद चाप्यष्ट चन्द्रकम् चिन्ने चर्मणि खड्गे च शक्तिं चिक्षेप सोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् कोपाद् मातो निशुम्भोत शूलं जग्राह दानवः आयान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् अविधायता आविधाय आविदयात् आविद्यायथ आविद्या गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुं हस्तं तमायन्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैर् अपात्यत भूतले. At first, and if you want to, that halfway point is at tam. So tataf parashu hastam tam. Okay. ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैर् पातयत Apatayat. ओके आहत्य देवी बाणौघैर् अपातयत भूतले तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संकृतः प्राप्य यौ हन्तुमम्बिकाम् प्रययौ हन्तुमम्बिकाम् सरस्ततस्ततात्युच्चैर्गृहीत परमायुधैः भुजैरस्त्राभिरतुलैर्व्याप्याशेषं बभौ नभः. With that first second line, first word,
भुजैरष्टाभिरतुलैर् भुजैरष्टाभिरतुलैर्व्याप्या शेषं बभौ नभः तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषश्चकारातीव दुःसहं पूरयामास ककुभौ निजघण्टास्वनेन च सं- सं- समस्तदै समस्तदैत्यसैन्यानां तेजो वदविदायिना ततः सिंहो महानादैस्त्यजत्येब त्याजिते त्याजितेभ त्याजितेब महामदैः पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं क्ष्ममताडयत् कराभ्यां तन्निनादेन प्राक्स्वनस्ते तिरोहिताः अट्टाटहासमहिष अट्टाटहासम् अशिवं शिवदूती चकारः तैशब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ दुरात्मं तिष्ठ तिष्ठेति व्याज व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैर् आकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्नि कूटाभ सा निरस्ता महोल्कया You can stop there. सिं Stop there. सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्गातनिःस्वनो घोरो जितवाना वनिपते शुम्भामुक्ताञ्चरान् देवी शुम्भस्तत्प्रहिताञ्चरान् चिच्छेद स्वशरैरुग्रैः शतशोथसहस्रशः सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानतं सा तदा बिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भ सम्प्राप्य चेतनामातकार्मुकः आजगानसरैर्देवीं कालीं केसरिणां तथा केसरिणां तथा पुनश्चाकृत्वा बहुनाम् अयुतां तु नजेश्वरः चक्रायुधेन दितिजश्चेदयामास चण्डिकाम् First time कृत्वा बाहूनां. कृत्वा बाहूनाम्. Yeah, okay, keep going. ततो भगवती क्रुद्धा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वशरैः छायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुं दैत्यासेना समावृतः तस्या पतत एवाशु गदां चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलं समाददे स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भम् अमरार्तनं हृदि विव्याधशूलेन वेगविद्येन चण्डिका विनश्य तस्य शूलेन हृदयानिश्रितोपराः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवा तताः शिरश्चिच्छेद खड्गेन ततो सवपतद्भुवि. First line, last word. First line, last. Swanavattataha.
ततः सिंहश्च खड्गोग्रं दंश्चक्षुर्नसिरोदरान् अशुरांस्तांस्तथा काली शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्नात् केचनेषुर्महाशुराः ब्रह्माणि मन्त्रभूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराही तुण्डगातेन केचिच्चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाः कृता वज्रेण चैन्द्रीहस्ताग्रविमुक्तेन तथा परे First line, last two words. Danavah kritaha. दानवाः कृताः केचिद्विनुशराशुरा केचिन्नास्तमहाहवात् भक्षिताश्चापरे काली शिवदूती मृगातिपायैः ॐ First line, middle word. Kechin nashta. केचिन्नष्टा सत्यासन्तु यजमानस्य कामाः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियताः प्रणताः स्मतां साङ्गायै सायुधायै सपरिवारायै सर्वात्मिकायै वाग्भवबीजाधिष्ठात्रया श्रीमहाकाल्यै नमः Bijadishtatre. वाग्भवबीजाधिष्ठात्रे We'll go to chapter 10. So let's quickly tell through the meaning. It's also a small chapter. So we kind of, went through a whole bunch of people, right? The battle that happened all the way from Madhukaitabha in chapter 1, right, to Nishumbha in chapter 9. And as we were kind of going through it, right, like I was telling the significance of what each of them represent, which I'll kind of maybe send it in the end of this class. So what each of them, Madhu is sweet, like we spoke about, Kaitabha is, like hatred towards something and all these various things. And we saw about Rakta Bija, which is like unquenchable desire that is actually there. And Nishumbha is something, our feeling of things which belong to us, right? So it is kind of everything which is associated with us except ourselves, right? So like we always said is, we like things only because it is somehow connecting to us. If something was not connecting to us, we generally don't care about it, right? All has to connect back to us, then we end up liking it. So Nishumbha is talking about our possessions, which are all things which are connecting to us in some way, our family, friends, relatives, things, material things, or anything which is connecting to us. Shumbha is the final thing in that, which is our own ego, our feeling that it is me, right? Which is the last thing. Now, for those who remember from Narayanam, I don't know how many of you remember when we did 5, 6, 7, and all the chapters there, it talked about Mahat, which was the universal consciousness. And the next layer which came was a layer of individuality. Because without that individuality existing, everything else is irrelevant, right? Because that's the next step. That's how you move away from the universal consciousness, is having the feeling of individuality, right? Which is called as ahankaram. Ahankaram doesn't mean arrogance in the Sanskrit term. Ahankaram means a feeling of ego, feeling of me, right? That is there. So this Shumbha is actually referring to that feeling of me, which is the final kind of the thing that Devi is going to get rid of, is getting rid of that ego that we all have, right? Because once that ego goes, then everything which is surrounding, then the attachment of things to the ego is also gone, because the ego itself, your individuality itself is gone. So that is the representation here of getting rid of Shumbha, right? So anyway, so once this conversation starts, like we saw how the sage is continuing the story. So when Nishumbha is gotten rid of in the 9th chapter, right? Then at that time, when all the lot of these asuras and this armies, everybody is gotten rid of. All the major commanders, everybody is gotten rid of. Shumbha is like the last man standing right now. So so Shumbha is telling, like it's again, remember, it is the ego, right? So he's telling Devi here that it's not a big deal, that you got rid of all of these people because you don't have the strength. You had all these other people who came out of you.
right? This Brahmani, Vaishnavi, and all of them came, and you have all these people who are there to help you out, and you are able to get rid of all of the people. But for you, if you're truly powerful and mighty, you fight with me one on one. Why do you have all these associates who are there to help you out, right? So he's saying you kind of get rid of all of them and fight with me one on one. So at that time, so Devi is now telling Shumba here that she says that you are thinking that all these people are actually different, right? She says all of them are just me. They're just extensions of me. They're just people or beings which have actually come out of me, of my own power, right? If you don't want to fight, and if you want to fight one on one, that's fine. I will absorb all of them back into me, because at the end of the day, they all came out of me, right? So with this, what happens is all these devis who would actually come out of this Chandika, out of Amba, so they all go and merge back. So Brahmani, Vaishnavi, the Kali who is there, Aindri, all of them go and eventually merge into this one Devi who was originally there, which was Kaushiki, who came out of Parvati's Kosha. She kind of becomes that same one Devi again. So, and then between them, the battle actually starts between Shumbha and Devi. And like always, this battle goes on with whatever Devi is throwing, he's able to get rid of it. Whatever he is throwing, Devi is able to get rid of it. The battle goes on for a long time. Finally, once he's extinguished with all the weapons and everything that Shumba has, he finally comes to fight with his bare hands. So then it happens that he both of them go up in the air, and they both fight with their bare hands. And then everybody is wondering, what is going to happen, because the Shumba is, because it is so hard to get rid of one's ego, right? So in this, so it's very hard to get rid of Shumba, and people are thinking, how is Devi going to get rid of Shumba? Finally, she's able to knock him down and put a spear through him and completely extinguish Shumba out, right? So the ego is completely eradicated finally. So once Shumba is also gone, then there's no other people. All the asuras who are left essentially run away, because this main person, the leader, is actually gone. The ego is killed. Nothing else is going to exist anymore. So once all of that is gone, then the devas and everybody feel happy. There is just talks about how there is calmness everywhere, because it started with Shumbha and Nishumbha kind of taking over everything that the devas had. That's kind of how it started in the 5th chapter, right? And then from there, finally, everything, devas get everything back at the end of this chapter. So with this, all the various the things that the sage, Sumedas is telling of all the asuras that the Devi is getting rid of, finally, with Shumba, that comes to an end here in the 10th chapter. And 11th chapter is really just Narayani's stuti. So devas do a stuti to Devi for getting rid of Shumba, Nishumba, Rakta Bija, and all of them. Okay, so we'll start with, let's see who I had today. Jyotiji, you can be a student, and Anita, can you be a student in the first half? Sure, sir. Okay. Om Rishiruvacha Nishumbham Nihatam Drishtva Bhrataram Pranasammitam Hanyamanam Balam Chaiva Shumbhaha Putih Shumbah Kriddho Bravit Vachaha. One word. Om Rishiruvacha Nishumbham Nihatam Drishtva Bhrataram Pranasammitam Hanyamanam Balam Chaiva Shumbhah Kriddho Bravit Vachaha. ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसम्मितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः निशुम्भं निहतं दृष्ट्वा भ्रातरं ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसम्मितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्विजः. Bravitvachaha. Oh, ब्रवीद्वचः. Okay. ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा प्रातरं प्राणसम्मितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः. ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा प्रातरं प्राणसम्मितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः. Bala vale pad dushte, double the bala vale pad dushte tvam ma durge garbhamavaha anyasam balamashritya yudhyase yati manini, long e.
बलाबले पादुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनी बलाबले पादुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनी बलाबले पादुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनी बलाबले पातुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनी बलाबले पातुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनी देव्युवाच एकैवाहं जगत्यत्र द्वितीया का ममापरा पश्येता दुष्टमय्येव विशन्त्यो मत् विभूतयः. So here's what Devi is saying. There's only one of me. There's no other me, right? And all of them are just my vibhuti, means they are just my extensions of my powers who are just taking different forms. देव्युवाच एकैवाहं जगत्यत्र द्वितीया का ममापरा पश्येता दुष्टमय्येव विशन्त्यो मद्विभूतयः. देवी उवाच एकैवाहं जगत्यत्र द्वितीया का ममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः. देवी उवाच एकैवाहं जगत्यत्र द्वितीया का ममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः. देवी उवाच एकैवाहं जगत्यत्र द्वितीया का ममापरा पश्यैता तुष्टमय्येव विशन्त्यो मद्विभूतयः. देवी उवाच एकैवागं जगत्यत्र द्वितीया का ममापरा पश्यैता तुष्टमय्येव विशन्त्यो मद्विभूतयः. ततः पुट इस ततस् समस्तास्ता देव्यो ब्रह्माणि प्रमुखा लयम् तस्या देव्यास्तनौ जग्मुर. If you have a ray or ra, that put a ir first. Jagmur. Next word starts with a a. Ekaivasit tadambika. ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुर् एकैवासी तदाम्बिका. ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुर् एकैवासी तदाम्बिका. ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुर् एकैवासी तदाम्बिका. ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुर् एकैवासीत् तदाम्बिका. ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुर् एकैवासीत् तदाम्बिका. देव्युवाच अहं विभूत्या बहुभिर्. Again same thing, ir sound, बहुभिर्. Next word starts with the e. Iha रूपैर् यदा स्थिता तत् संहृतं मयैकैव तिष्ठां याजौ स्थिरो भव. देव्युवाच अहं विभूत्या बहुभिर् इह रूपैर्यदा स्थिता तत् संहृतं मयैकैव तिष्ठां याजौ स्थिरो भव. देवी उवाच अहं विभूत्या बहुभिर् इह रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव.
देव्युवाच अहं विभूत्या बहुभिर्इह रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। देवी उवाच अहं विभूत्या बहुभिर्इह रूपैर्यथा स्थिता तत्संहृतं मयैकैव तिष्ठां याजौ स्थिरो भव। देवी उवाच अहं विभूत्या बहुभिर्इह रूपैर्यथा स्थिता तत्संहृतं मयैकैव तिष्ठां याजौ स्थिरो भव। ऋषिरुवाच ततः पुट एफ ततः प्रववृते युद्धं देव्याः पुट इश देव्याः शुम्भस्य चोभयोः पश्यतां सर्वदेवानां ब्रेक दट मा इम देवानां नेक्स्ट वर्ड असुराणां च दारुणम् ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणम् ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणम्। ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणम्। ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य शोभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणम्। ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणम्। Next one, little bit of a tongue twister. Sharavarshaihi, put ish. Sharavarshaish, shitaihi, another ish. Shitaish, shastrais, tatastrais, because tata astrais. So tatastrais, chaiva darunaihi. So like I said, that ish and cha, wherever it is coming, we should just learn to separate it out, like stop at the ish, start with the cha, okay? So shara varshaish, shitaish, shastrais, tatastrais, chaiva darunaihi, tayor yuddham abhut bhuyah, put is tayor yuddham abhut bhuyas sarva loka bhayankaram. शरवर्षैश्चितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम् शरवर्षैश्चितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम्। शरवर्षैश्चितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम्। शरवर्षैश्चितैश्चैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धम् अभूद्भूयः सर्वलोकभयङ्करम्। शरवर्षैश्चितैश्चैव दारुणैः तयोर्युद्धम् अभूद्भूयः सर्वलोकभयङ्करम्. The first line le tathas a sound, okay? Tathasтрaish. Second half. Okay. Yes. Divyanyasthani chatasho mumuche yanyathambika babanja tani daityendras tat pratighata kartrubihi. दिव्यान्यस्थानि शतशो मुमुचे यान्यथाम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका
बभञ्च तानि दैत्येन्द्रस्तत्प्रतीघातकर्तृभिः दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका बभञ्च तानि दैत्येन्द्रस्तत्प्रतीघातकर्तृभिः दिव्यान्यस्त्राणि शतशो मुमुचे यान्यताम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रीतिकातकर्तिभिः तत्प्रतीकातकर्तृभिः दिव्यान्यस्त्राणि शतशो मुमुचे यान्यताम्बिका बभञ्जतानि प्रतीकातकर्तिभिः मुक्तानि तेन चास्त्राणि short e दिव्यानि short e परमेश्वरी long e भभंज लीलयैवोग्र हुंकारोच चारणादिभिः. Again, that sound hum, which is Devi, she's saying the sound hum to get rid of some of the astram and the shastram, everything that he's actually throwing. With that sound, she's getting rid of it. Muktani tena chastrani divyani parameshwari bhabhanjalila hunkaro-charanadibihi. मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्र हुङ्कारोच्चारणादिभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्र हुङ्कारोच्चारणादिभिः ततः put ish ततः शरशतैर देवीं im. Next word starts with a. आच्छादयत सोऽसुरः सापि तत् कुपिता देवी long e धनुश्चिच्छेद चेशुभिः. ततः शरशतैर्देवीम् आच्छादयत सोऽसुरः सापि तत् कुपिता देवी धनुश्चिच्छेद चेशुभिः. ततः शरशतैर्देवीम् आच्छादयत सोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेशुभिः ततः शरशतैर्देवीम् आच्छादयत सोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेशुभिः ततः शरशतैर्देवीम् आचादयत सोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेद चेशुभिः ततः शरशतैर्देवीम् आचादयत सोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेद चेशुभिः छिन्ने धनुषि दैत्येन्द्रस् तथा शक्तिमता ददे चिच्छेद देवी long e चक्रेण तामप्यस्य करे स्थिताम्. छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमता ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम्. छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम्. छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम्. छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमता ददे चिच्छेददेवी चक्रेण
तामप्यस्य करे स्थिताम् छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमता कतते चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम् First line, last word. Shaktimata dade. शक्तिमता तते Tatah, put a ich sound. Tatah khadgam upadaya. Shtata chandram cha bhanumat. Abhyadhavat tada devim, long e. Daityanam, breaking at that ma. Daityanam adhipeshwarah. ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तदा देवीं दैत्यानाम् अधिपेश्वरः ततः खड्गम् उपादाय शतचन्द्रं च भानुमत अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः ततः खड्गम् उपादाय शतचन्द्रं च भानुमत अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः ततः खड्गम् उपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तदा देवीं दैत्यानाम् अधिपेश्वरः ततः खड्गम् उपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तदा देवीं दैत्यानाम् अधिपेश्वरः तस्यापतत एवाशु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः पुट इष् मुक्तैः शितैर्बाणैः another ish sound बाणैः चर्म चार्ककरामलम that's one word तस्यापतत एवाशु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः शितैर्बाणैः चर्मचार्ककरामलम् तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैः शितैर्बाणैश्चर्मचार्ककरामलम् तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैः शितैर्बाणैश्चर्मचार्ककरामलम् तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैर्षितैर्बाणैश्चर्मचार्ककरामलम् तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैर्षितैर्बाणैश्चर्मचार्ककरामलम् We'll switch halfway. Ratiji, you can be student, and Vikram, you can be student. Hatashvaha, put is Hatashvas sa tada daityash Chinna dhanva visaratihi Jagraha mudgaram ghoram, breaking at that ma, ghoram Ambika nidhanodhyatah हताश्वस्य तदा दैत्यश्छिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरम् अम्बिकानिधनोद्यतः हताश्वस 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 तदा दैत्यश्छिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरम् अम्बिकानिधनोद्यतः Chicheda patatas, that's one word, long word because of that S symbols coming there. Chicheda patatas tasya mudgaram nishitaihi, again ish sound, nishitaish sharaihi tathapi sobhya dhavatam mushtimudhyamya vegavan.
छिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान्. That last word again, mushtimudyamya. मुष्टिमुद्यम्य वेगवान्. Thank you. चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी long e talenorasya thadayat. That's one word. So with the mushti, with his fist, he's then hitting on the chest of Devi. He's coming to battle. He hits on the chest and she pushes him back, and then they start battling with bare hands. Samushtim patayamasa hridaye daityapungavah देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत. समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत. समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपात महीतले स दैत्यराजः पुट इस दैत्यराजस् सहसा पुनरेव तथोत्थितः. So again he gets up after he's fallen down. तलप्रहाराभिहतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः. तलप्रहाराभिहतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः. तलप्रहाराभिहतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः. तलप्रहाराभिहतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः तलप्रहाराभिहतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्. So uchchai, remember that word, प्रगृह्योच्चैर् ir देवीं इं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका. उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका. उत्पत्य च प्रगृह्योच्चैर्देवीं गहनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका. उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका. उत्पत्य च प्रगृह्योश्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका. उत्पत्य च प्रगृह्योश्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका. नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः पुट F sound चक्रतुः प्रथमं सिद्ध मुनि विस्मयकारकम्.
नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकम् नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकम् नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकम् नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धं विस्मयकारकम् नियुद्धं खे तथा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धं मुनि विस्मयकारकम्. Like I said, because they're battling in hand, all the munis, all the sages are astonished by looking at how they are battling with bare hands. Tato niyuddham suchiram कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेप धरणीतले. Finally, she puts him down on earth. तथो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेप धरणीतले. ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले. ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले. ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले. ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले. स क्षिप्तो धरणीं प्राप्य मुष्टिम् उद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया. स क्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया. सक्षिप्तो धरणीं प्राप्य मुष्टिम् उद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया. सक्षिप्तो धरणीं प्राप्य मुष्टिम् उद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया. सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया. सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया. तमायान्तं ततो देवी long e सर्व दैत्य जनेश्वरं जगत्यां पातयामास भित्वा शूलेन वक्षसि. So finally with the shulam, with the spear, she gets rid of him. तमायान्तं ततो देवी सर्व दैत्य जनेश्वरं जगत्यां पातयामास भित्वा शूलेन वक्षसि. तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि. तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि. तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि. तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि. स गतासुः पुट f गतासुः पपातोर्व्यां देवी long e शूलाग्र भिक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां. So साब्धिद्वीपां स पर्वताम्. स गतासुः पपातोर्व्यां देवी शूलाग्रभिक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां स पर्वताम्. स गतासु पपातोर्व्यां देवी
शूलाग्रविक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वतां स गतासु पपातोर्व्यां देवी शूलाग्रविक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वताम् स गतासुः पापतोर्व्यां पपातोर्व्यां स गतासुः पपातोर्व्यां देवी विक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वताम् स गतासुः पपातोर्यां देवी शूलाग्रविक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वताम्. It's been to Prithvi, Dvipa, Parvata, just all the way, everything is getting shaken because he's a big asura who's finally getting killed. Tataha, put a F, Tatah, Prasanna Makhilam, Hate Tasmin Duratmani, Jagat Swasthya Vapa, one word, Swasthya Vapa, Nirmalam Cha Bhavan Nabaha. ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत् स्वास्थ्यमतीवाप निर्मलं चाभवन्नभः. ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत् स्वास्थ्यमतीवाप निर्मलं चाभवन्नभः. ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत् स्वास्थ्यमतीवाप निर्मलं चाभवन्नभः. ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत् स्वास्थ्यमतीवाप निर्मलं चाभवन्नभः. ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत् स्वास्थ्यमतीवाप निर्मलं चाभवन्नभः. उत्पात मेघाः पुट इस मेघास् सोल्का ये प्रागा संस्ते शमं ययुः सरितो मार्गवाहिन्यस इस तथा संस्तत्र पातिते. उत्पातमेघाः सोल्काये प्रागा संस्ते शमं ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते. उत्पातमेघाः सोल्काये प्रागा संस्ते शमं ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते. उत्पातमेघाः सोल्काये प्रागा संस्ते शमं ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते. उत्पातमेघाः सोल्काये प्रागा संस्ते शमं ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते. उत्पात्य मेघाः सोल्काये प्रागा संस्ते शमं ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते. ततो देवगणाः पुट इस देवगणाः सर्वे हर्ष निर्भर मानसाः बभूवुर्निहते तस्मिन् गंधर्वा ललितं जगुः. So everybody is happy. Devas, Gandharvas, everybody is happy about this. ततो देवगणाः सर्वे हर्ष निर्भर मानसाः बभूवुर्निहते तस्मिन् गंधर्वा ललितं जगुः. ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगुः. ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगुः. ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगुः. ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगुः. अवादयंस् तथैवान्ये न नृतुष् चाप्सरो गणाः च अप्सरो गणाः all the apsaras चाप्सरो गणाः बभुः पुट F बभुः पुण्यास्
Tatha Vataha, another is Vatas. Suprabhobhut Divakaraha. So Suprabhobhut, one word, and then Divakaraha. Jajvalush Chagnayaha, put ish Chagnayash. Shantaha, another ish Shantash. Shanta Dik Janita Swanaha. See, everything comes to a calm after this, after all this thing that went off. The Devas finally they get back their strength. You know, the Gandharvas are all happy. You know, there's just peace everywhere, and the sun is shining in full glory, which means that there's no other atrocities going on because that entire group of Daityas have been gotten rid of. Avadayanstathaivanye nandrutushchapsaro ghanah Vavuh punyastatha vata suprabho bhudivakarah Jajvalushchagnayah shanta shanta dikjanita swanah. Om. Avadayanstathaivanye nandrutushchapsaro ganaha Vavuh punyastatha vatas suprabho bhudivakarah Jajvalushchagnayah shantas Shanta Digjanitasvanaha Avadayam Stathaivanye Nandrutus Sapsaro Ganaha Vavuh Punyas Tatha Vatas Suprabho Bhudivakaraha Jajvalas Chagnayas Shantas Shanta Digjanitasvanaha Om. Avadayam stathaivanye nandrutushchapsaro ganaha vavuh punyasthatha vata suprabho bhudivakarah jajvalushchagnayah shanta shanta digjanitasvanaha. Om. Avadayam stathaivanye nandrutushchapsaro ganaha vavuh punyasthatha vata suprabho bhudivakarah jajvalushchagnayah shanta shanta digjanitasvanaha. Om. Satya santu yajamanasya kamaha Namo devyai mahadevyai shivayai satatam namaha Namah prakrityai bhadrayai niyatah pranatasmatam Sangayai sayudhayai saparivarayai sarvatmikayai Simhavahinyai trishula pashadharinyai namaha. Satya Santu Yajamanasya Kamaha O Namo Devyai Mahadevyai Shivayai Satatam Namaha Namah Prakrityai Bhadrayai Niyatah Pranatasmatam Sangayai Sayuthayai Saparivarayai Sarvatmikayai Simhavahinyai Trishula Pashatharunyai Namaha. Satya santu yajamanasya kamaha Om Namo Devyai Mahadevyai Shivayai Satatam Namaha Namah Prakrityai Bhadrayai Niyatah Pranatasmatam Sangayai Sayudhayai Saparivarayai Sarvatmikayai Simhavahinyai Trishula Pashadharinyai Namaha. In the class here. For those of you who are in the Chicago area, you know, there's a Saturday Parayanam happening in Buffalo Grove, which is the monthly Parayanam. So last 2 months have been happening in Buffalo Grove. So I think March is going to be in Vernon Hills anyway. So also if you're able to come, you can just RSVP. I think I've added all of you to that monthly group. So just RSVP to Priya, you know, whenever you're able to join. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Thank you, everyone. Thank you. Thank you, Bye, everyone. Rajesh. Thank you, Have a Rajesh. good day. Bye. Bye. Bye.